ॐ नमो भगवते वासुदेवाय। नारद उवाच। कल्पस्त्वेवं परिव्रज्य देहमात्रावशेषितः ग्रामैकरात्रविधिना निरपेक्षश्चरेन्मही बिभृयाद्यद्यसौ वासः कौपीनाच्छादनं परं त्यक्तन्न दण्डलिङ्गादेरन्यत्किञ्चिदनापदि एक एव चरेद्भिक्षुरात्मा रामो नपाश्रयः सर्वभूतसुहृच्छान्तो नारायणपरायणः पश्येदात्मन्यदो विश्वं परे सदसतो व्यये आत्मानं च परं ब्रह्म सर्वत्र सदसन्मये सुप्तप्रबोधयोः सन्धावात्मनो गतिमात्मदृक् पश्यन् बन्धं च मोक्षं च मायामात्रं न वस्तुतः नाभिनन्दे ध्रुवं मृत्युमध्रुवं वास्य जीवितं कालं परं प्रतीक्षेत भूतानां प्रभवाप्ययं नासच्छास्त्रेषु सज्जेत नोपजीवेत जीविकां वादवादांस्त्यजेत्तर्कान् पक्षं कञ्चन संश्रयेत् न शिष्याननुबध्नीत ग्रन्थान्नैवाभ्यसेद्बहून् न व्याख्यामुपयुञ्जीत नारम्भानारभेत् क्वचित् न यतेराश्रमः प्रायो धर्महेतुर्महात्मनः शान्तस्य समचित्तस्य बिभृयादुत वा त्यजेत् अव्यक्तलिङ्गो व्यक्तार्थो मनीष्युन्मत्तबालवत् कविर्मूकवदात्मानं सदृष्ट्या दर्शयेन्द्रिणाम् अत्राप्युदाहरन्तीममितिहासं पुरातनं प्रह्रादस्य च संवादं मुनेराजगरस्य च तं शयानन्धरोपस्थे कावेर्यां सह्यसानुनि रजस्वलैस्तनूदेशैर्निगूढामलतेजसं ददर्शलोकान् विचरन् लोकतत्त्वविवित्सया वृतो मात्यैः कतिपयैः प्रह्रादो भगवत्प्रियः कर्मणा कृतिभिर्वाचा लिङ्गैर्वर्णाश्रमादिभिः न विदन्ति जनायं वै सोऽसाविति न वेति च तन्नत्वाभ्यर्च्य विधिवत्पादयोः शिरसा स्पृशन् विवित्सुरिदमप्राक्षीन्महाभागवतोऽसुरः बिभर्षिकायं पीवानं सोद्यमो भोगवान्यथा वित्तञ्चैवोद्यमवतां भोगो वित्तवतामिह भोगिनां खलु देहोऽयं पीवा भवति नान्यथा न ते शयानस्य निरुद्यमस्य ब्रह्मन्नुहार्थो यत एव भोगः अभोगिनोऽयं तव विप्रदेहः पीवा यतस्तद्वदनः क्षमञ्चेत्। कविः कल्पो निपुणदृक्चित्रप्रियकथः समः लोकस्य कुर्वतः कर्म शेषे तद्वीक्षितापि वा। नारद उवाच। स इत्थं दैत्यपतिना परिपृष्टो महामुनिः स्मयमानस्तमभ्याह तद्वागमृतयन्त्रितः। ब्राह्मण उवाच। वेदेदमसुरश्रेष्ठ भवान्नन्वार्यसम्मतः ईहो परमयोर्नृणां पदान्यध्यात्मचक्षुषा यस्य नारायणो देवो भगवान् हृद्गतः सदा भक्त्या केवलया ज्ञानं धुनोति ध्वान्तमर्कवत्। अथापि ब्रूमहे प्रश्नांस्तव राजन्यथाश्रुतं सम्भावनीयो हि भवानात्मनः शुद्धिमिच्छताम् तृष्णया भववाहिन्या योग्यैः कामैरपूरया कर्माणि कार्यमाणोऽहन्नानायोनिषु योजितः यदृच्छया लोकमिमं प्रापितः कर्मभिर्भ्रमन् स्वर्गापवर्गयोर्द्वारं तिरश्चां पुनरस्य च अत्रापि दम्पतीनां च सुखायान्यापनुत्तये कर्माणि कुर्वतां दृष्ट्वा निवृत्तोऽस्मि विपर्ययम् सुखमस्यात्मनो रूपं सर्वेहोपरतिस्तनुः। मनःसंस्पर्शजान् दृष्ट्वा भोगान् स्वप्स्यामि संविशन्। इत्येतदात्मनः स्वार्थं सन्तं विस्मृत्य वै पुमान् विचित्रामसति द्वैते घोरामाप्नोति संसृतिम्। जलं तदुद्भवैश्छन्नं हित्वा ज्ञो जलकाम्यया मृगतृष्णामुपाधावेद्यथान्यत्रार्थदृक्स्वतः देहादिभिर्दैवतन्त्रैरात्मनः सुखमीहतः। दुःखात्ययञ्चानीशस्य क्रियामोघाः कृताः कृताः आध्यात्मिकादिभिर्दुःखैरविमुक्तस्य कर्हिचित्। मर्त्यस्य कृच्छ्रोपनतैरर्थैः कामैः क्रियेत किम्। पश्यामि धनिनां क्लेशं लुब्धानामजितात्मनां भयादलब्धनिद्राणां सर्वतोऽभिविशङ्किनाम्। राजतश्चोरतः शत्रोः स्वजनात् पशुपक्षितः अर्थिभ्यः कालतः स्वस्मान्नित्यं प्राणार्थवद्भयं शोकमोहभयक्रोधरागक्लैब्यश्रमादयः। यन्मूलास्युर्नृणां जह्यात् स्पृहां प्राणार्थयोर्बुधः। मधुकारमहासर्पौ लोकेऽस्मिन्नो गुरूत्तमौ वैराग्यं परितोषं च प्राप्ता यच्छिक्षया वयम्। विरागः सर्वकामेभ्यः शिक्षितो मे मधुव्रतात् कृच्छ्राप्तं मधुवद्वित्तं हत्वाप्यन्यो हरेत्पतिम्। अनीहः परितुष्टात्मा यदृच्छोपनतादहं नो चेच्छजे बह्वहानिमहाहिरिव सत्त्ववान्। क्वचिदल्पं क्वचिद्भूरि भुञ्जेन्नं स्वाद्वस्वादु वा क्वचिद्भूरि गुणोपेतं गुणहीनमुत क्वचित्। श्रद्धयोपाहृतं क्वापि कदाचिन्मानवर्जितं भुञ्जे भुक्त्वाथ कस्मिंश्चिद्दिवानक्तं यदृच्छया। क्षौमं दुकूलमजिनं चीरं वल्कलमेव वा वसेन्यदपि सम्प्राप्तं दिष्टभुक्तुष्टधीरहं। क्वचिच्छयेधरोपस्थे तृणपर्णाश्मभस्मसु क्वचित्प्रासादपर्यङ्के कशिपौ वा परेच्छया। क्वचित् स्नातोऽनुलिप्ताङ्गः सुवासास्रग्व्यलङ्कृतः रथे भाश्वैश्चरे क्वापि दिग्वासाग्रहवद्विभो। नाहन्निन्देन च स्तौमि स्वभावविषमञ्जनम् एतेषां श्रेय आशासे उतैकात्म्यं महात्मनि। विकल्पं जुहुयाच्चित्तौ तां मनस्यर्थविभ्रमे मनोवैकारिके हुत्वा तन्मायायाञ्जुहोत्यनो। आत्मानुभूतौ तां मायाञ्जुहुयात् सत्यदृङ्मुनिः ततो निरीहो विरमेत् स्वानुभूत्यात्मनि स्थितः। स्वात्मवृत्तं मयेत्थन्ते सुगुप्तमपि वर्णितं व्यपेतं लोकशास्त्राभ्यां भवान् हि भगवत्परः। नारद उवाच धर्मं पारमहंस्यं वै मुने श्रुत्वा सुरेश्वरः पूजयित्वा ततः प्रीत आमन्त्र्य प्रययौ गृहम्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे युधिष्ठिरनारदसंवादे यतिधर्मे त्रयोदशोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं। गोविन्द गोविन्द।